वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं कृष्णौ वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानारण्यनमुत्सवं यज्ञात्वा मुनयः सर्वे परं सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यदन्ति च। मम योनिर्महः ब्रह्मा तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मुक्तयः सम्भवन्ति याः तासां ब्रह्ममहद्योनिः अहं बीजप्रदः। सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्मा प्रकाशकमनामयं सुखसङ्गेन बध्नाति कर्म ज्ञानयज्ञेन चानघ। रजो रागात्मको विद्धि तृष्णसङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं। तमस्त्वज्ञानो विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्रापि योगक्षेमं तन्निबध्नाति भारत। सत्त्वं सुखे संजयति राजकर्मणि ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजसत्त्वं तमश्चैव तमस्सत्त्वं रजस्तदा। सर्वद्वारेषु देहेष्विन् प्रकाश उपाध्यायते ज्ञान यदा तदा विवृद्धं सत्त्वमित्युत। लोभप्रवृत्तिरारम्भः कर्मणां समस्पृहा रजसेतानि जायन्ते वृद्धे कुरु नन्दन। भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमसेतानि जायन्ते वृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धि तु प्रलये यान्ति देहभृत् तदोत्तम विदान् लोकान् अमरान्तविपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम्। सत्त्वस्तज्ञानते ज्ञानं रजसो लोभ एव च प्रमादो मोह तमसो भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति स्वस्था मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिश्च अधो गच्छन्ति तामसाः। नान्यं गुणेभ्यः कर्तारे यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति। गुणानेतानतीत्यत्रीन् देहे देहसमुद्भवं जन्ममृत्युदुरा दुःखैर्विमुक्तोऽमशमश्नुते। कैलिङ्गे स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथयिञ्चेतान् स्त्रीन् गुणान् अतिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिश्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निरुक्तानि
काङ्क्षति उदासीन गुणैर्यो न विचाल्यते गुणाः वर्तन्ते इत्येव यो वतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोकाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणात्रित्रस्य उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणमतीत्यत्रि ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठानम् अमृतस्यास्य एव च शाश्वतस्य च धर्मश्च सुखसैकानिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। योगेशं सच्चिदानन्दौ वासुदेवौ व्रजप्रियं धर्मसंस्थापकौ कृष्णौ वन्दे जगद्गुरुं।